पौष पौर्णिमा विशेष देवी स्तुती स्तोत्र। नमस्ते पुंडरीकाक्षे देवीं परमदेवतां कालीं त्रिनेत्रां वरदां शाम्भवीं शाङ्करीं शिवां भक्तिप्रियां भक्तिरूपां भवानीं भववल्लभां भैरवीं भीमवदनां भीमां भीमाननां शुभां वैष्णवीं च विष्णुरूपां च विष्णुकार्यकरीं क्रियां संहारकारिणीं सृष्टिकारिणीं स्थितिकारिणीं कपर्दिनी करालाक्षीं चन्द्रशोभितमस्तकां श्यामां श्वेतं तथा गौरीं विचित्रां चित्रसुन्दरीं कौमारीं शक्तिदात्रीं च देवानां शक्तिरूपिणीं चतुर्भुजां च द्विभुजां षड्भुजाष्टभुजां तथा देवीं दशभुजां कालीं बाहुषोडशसंयुताम् अष्टादशभुजां कालस्वरूपां लक्षनेत्रिणीं सहस्रचरणां कोटिचविनिष्फलरूपिणीं स्थूलां शुद्धां च सूक्ष्मां च खर्वां चातमहत्तमां दीर्घजिह्वामप्रमेयां स्तवनीयां बृहच्छिलां कामरूपां कामगमां मन्त्ररूपां जगन्मयीं ब्रह्माण्डकोटिजठरां सर्वामाकाशवासिनीं विन्ध्याद्रिनिलयां शैलतनयां लोकपावनीम्।